ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 52 पाठः प्रवृत्तः। तस्मिन् पाठे पद्दन्नो मासरन्नषसन् यूषन् दोषन्यकिञ्चकन्नुदन्नासञ्चस्पृशतिषु इति सूत्रान्तर्गतत्वेन यूष इति शब्दस्य शसादौ विभक्तौ परतः तत्र यूषन्नादेशपक्षे द्वितीयाविभक्तेः बहुवचने यूषणः इति यद्रूपम् अस्माभिः साधितं तत्र रसाभ्यां नोणः समानपदे इत्यनेन णत्वप्रसङ्गे णत्वस्य प्राप्तिः अप्राप्तिः च स्थानिवद्भावं पुरस्कृत्य अस्माभिः चर्चिता। तत्र विशेषेण तावत् पूर्वस्मादपि विधौ स्थानिवद्भावो भवति परत्वेन दृष्टस्य विधौ कर्तव्ये इति यः पक्षः भाष्ये स्थितः स तु पक्षः अनित्यः, नाम सर्वत्र न प्रवर्तते इत्यत्र भाष्ये प्रयुक्तः प्रविगणनीय इति ल्यवन्तः प्रयोगः भवति प्रमाणम्। तत्र यदि पूर्वस्मादपि परत्वेन दृष्टस्य विधौ कर्तव्ये स्थानिवद्भावः भवति इति उच्येत तर्हि तत्र अल्लोपस्य स्थानिवद्भावात् ल्यबिलघुपूर्वात् इत्यनेन सूत्रेण णेः लघुपूर्वत्वं न लभ्येत। णेः पूर्वं तादृशः वर्णः न लभ्येत यस्य लघुपूर्वत्वं स्यात्। तदा स्थानिवद्भावेन अकारः तत्र लभ्येत, तस्य च णकारपूर्वत्वं स्यात्। णकारः न लभ्येत यश्च अकारपूर्वः भवति। तेन प्रविगणय्य इत्यादीनि रूपाणि न स्युः। तर्हि भाष्यकारेण एतस्य प्रयोगस्य द्वारा एव इदं ज्ञापितं वर्तते यत् पूर्वस्मादपि विधौ परत्वेन दृष्टस्य परत्वेन दृष्टस्य विधौ कर्तव्ये, पूर्वस्मात् परत्वेन दृष्टस्य विधौ कर्तव्ये अजादेशः स्थानिवद्भावं न प्राप्नोति। नाम प्राप्नोति परन्तु नित्यतया न प्राप्नोति इत्येकं कारणं। ततः च तत्र हे गौः इत्यत्र सम्बुद्धिलोपः स्यात्। तत्र गोतोणित् इत्यनेन णितिपरतः अचोङणित् इत्यनेन वृद्धिः भवति। ओ स्थाने औ इति आदेशः भवति। यदि एषः औकारः स्थानिवद्भावं समवाप्य ओत्वधर्मः अर्थात् ओकारस्य धर्मं प्राप्नुयात् तर्हि एङः परत्वात् सुप्रत्ययस्य लोपः स्यात्। हे गौ इति अनिष्टं रूपं सम्बोधने लभ्येत। तदिदं रूपं हे गौः इत्येवं रूपेण एव यथा लभ्येत तदर्थं पूर्वस्मादपि विधौ स्थानिवद्भावः भवति इति अस्य पक्षस्य तत्र अनित्यत्वाङ्गीकारे एव प्रकृते च अस्य पक्षस्य नाम एवं रीत्या स्थानिवद्भावस्य अनित्यत्वादेव तत्र नाम तस्य अप्रवृत्त्या हे गौः इत्यादिषु सम्बुद्धिलोपो न भवति, अर्थात् सुप्रत्ययस्य लोपो न भवति, अपि तु सः तथैव तिष्ठति, तस्य श्रवणं तथैव तत्र भवति। अतः हे गौः इत्येव तत्र रूपं साध्यते इति एषः
शब्देन्दुशेखरग्रन्थस्थः कश्चन विचारः उद्ग्रन्थस्थः विचारः अत्र व्याख्यात्रा प्रतिपादितः यश्च अस्माभिः पठितः। ततः अस्य सूत्रस्य तु तत्र वस्तुतः पुष्णाति इत्यादीनि उदाहरणानि ज्ञेयानि इति व्याख्यात्रा तत्र उक्तम्। किञ्च यद्यपि पुष्णाति इत्यादिषु पुष्णाति इति पूर्वस्थितौ ष्टुत्वेनापि नकारस्य णत्वं भवितुम् अर्हति, तथा यदि रसाभ्यां णोनः समानपदे इत्यस्य सूत्रस्य सर्वाणि अपि उदाहरणानि प्रकारान्तरेण साधयितुं शक्यन्ते इति यदि, तर्हि तत्र उत्तरसूत्रार्थमिदं सूत्रम् अर्थात् अट्कुवाङ्मं व्यवायेऽपि इति वा अथवा ततः परतः णत्वप्रपञ्चं यद्वर्तते तत्र विद्यमानानां सूत्राणां कृते अस्य सूत्रस्य अनुवर्तनं भवतु, तेषां च एकवाक्यतया अर्थः सुज्ञातः भवतु इति एतदर्थं तत्र अस्य सूत्रस्य प्रयोजनं तु नितान्तं भवत्येव। अपि च सत्यमपि अस्ति, पुष्णाति नाम तत्र नकारस्य णत्वं स्तोश्चुनाश्चु इत्यनेन सिद्ध्यत्येव खलु। आम्, तादृशम् उदाहरणं द्रष्टव्यं यत्र रेफात् परतः साक्षात् नकारः लभ्यते। तादृशे उदाहरणे अस्य सूत्रस्य सङ्गतिः भवितुम् अर्हति, परन्तु तत्रापि अस्य नाम सूत्रस्य तत्र तेषु उदाहरणेषु अपि यत्र रेफात् परतः नकारः वर्तते तेषु उदाहरणेषु अपि प्रकारान्तरेण सिद्धिर्भवति वा न वा इति तु द्रष्टव्यं। परन्तु रेफात् परतः साक्षात् नकारः भवेत् इति एतादृशम् उदाहरणं चिन्तनीयं। यदि अभविष्यत् तर्हि तु निश्चयेन तत्र विज्ञाः वृद्धाः अथवा व्याख्यातारः तत्र दृष्टिं कुर्वन्ति स्म। भवतु, गच्छता कालेन द्रक्ष्यामः। आम्, ततः परं च अस्माभिः तत्र पूर्वत्रासिद्धेन स्थानिवत् इति वार्तिकं किञ्चन पठितं। तस्य वार्तिकस्य अर्थः दृष्टः यत् पूर्वत्रासिद्धे नाम असिद्धकाण्डे अर्थात् त्रिपाद्यां स्थानिवद्भावप्रवृत्तिः न भवति इति। तत्र आदेशः स्थानिवद्भावं न प्राप्नोति। समीचीनम्। अतः तत्र अयं विचारः प्रायः अस्माभिः अतोरोरप्लुतादप्लुते हसि च इत्यादि सूत्रपठनवेलायां तत्र व्याख्यायामपि श्रुतः इति अहं स्मरन्नस्मि। भवतु, यतः कानिचन लक्ष्याणि कानिचन उदाहरणानि तादृशानि वर्तन्ते येषां साधनाय तत्र असिद्धकाण्डे अर्थात् त्रिपाद्यां अथवा पूर्वोत्तरासिद्धकाण्डे अर्थात् त्रिपाद्यां तत्र स्थानिवद्भावः नापेक्षितः, अत एव स्थानिवद्भावः तत्र निषिध्यते। अस्मिन् विषये एव गतपाठस्य अन्ते अस्माभिः व्याख्यातुः पङ्क्तयः इमाः पठिताः। नन्वल्लोपस्य णत्वे कर्तव्ये, यतः णत्वविधिः तत्र असिद्धकाण्डस्थः विधिः भवति, त्रिपादिस्थः विधिः भवति। नन्वल्लोपस्य णत्वे कृते कथं स्थानिवद्भावः पूर्वत्रासिद्धेन स्थानिवत् इति निषेधात् णत्वस्य पूर्वत्रासिद्धीयत्वादित्यतः पूर्वत्रेति, अर्थात् पूर्वत्रासिद्धेन स्थानिवत् इति मूले दृश्यते। तत्र कथयन्नस्ति इति तु इह नास्ति इति मूले पश्यन्तु। इतः अग्रे अस्माभिः पठनीयं वर्तते। एतावत् पर्यन्तम्
अस्माभिः गतपाठे चर्चितम्। अयञ्च गतपाठः अजन्तपुल्लिङ्गप्रकरणस्य 52 पाठः आसीत्। अधुना तावत् प्रकरणस्यास्य अजन्तपुल्लिङ्गप्रकरणस्य 53 पाठः आरब्धः भवति। आम्, तर्हि तत्र किं कथयति? पूर्वत्रेति मूले उक्तवान् किम्? इति तु इह नास्ति। नाम पूर्वत्रासिद्धेन स्थानिवत् सत्यम् अस्ति, अयं नियमः अस्ति, परन्तु णत्वप्रसङ्गे अस्मिन् सद्यः णत्वविचारः यः आरब्धः वर्तते तत्र तु इदं न प्रवर्तते। कुतः न प्रवर्तते? जिज्ञासा जायते। यतोहि णत्वम् इदम् असिद्धकाण्डस्थं खलु। त्रिपाद्याम् अस्य अन्तर्भावः भवति। अतः कुतः अस्य अत्र प्रवृत्तिः न इत्युच्यते? तत्र उच्यते वार्तिकान्तरं वर्तते। नाम अस्य पूर्वत्रासिद्धेन स्थानिवत् इत्यस्य नियमस्य कश्चन सङ्कोचः वर्तते। स च सङ्कोचः नाम तस्य क्षेत्रस्य न्यूनीकरणं वर्तते। तच्च न्यूनीकरणम् अग्रिमेण वार्तिकेन क्रियमाणं वर्तते। तत्र कथयति मूले पश्यन्तु, तस्य दोषः संयोगादिलोपलत्वणत्वेषु इत्युच्यते। तस्य षष्ठ्यन्तं पदं भवति तच्छब्दस्य। तस्य इत्यनेन किं ग्राह्यं तदग्रे वक्ष्यति, व्याख्यात्रा एव वक्ष्यति। सद्यः पदविभागं पश्यामः। दोषः इति प्रथमान्तं पदं भवति। संयोगादिलोपलत्वणत्वेषु इति सप्तम्यन्तं सप्तमीविभक्तेः बहुवचनान्तं रूपं भवति। संयोगादिश्च लोपश्च संयोगादिलोपश्च लत्वञ्च णत्वञ्च संयोगादिलोपलत्वणत्वानि तेषु संयोगादिलोपलत्वणत्वेषु एवं विग्रहः अत्र कर्तव्यः। इतरेतरयोगद्वन्द्वसमासः अत्र वर्तते। संयोगादिलोपः इत्यत्रापि समासः वर्तते। संयोगः आदिः यस्य सः संयोगादिः, संयोगादेर्लोपः संयोगादिलोपः। एवं खलु। तत्र बहुव्रीहि गर्भ षष्ठी गर्भ इतरेतरयोगद्वन्द्वसमासः अत्र भवति। यथा संयोगादिः इत्यत्र बहुव्रीहिः वर्तते, संयोगादिलोपः इत्यत्र षष्ठीसमासः वर्तते। पुनः आहत्य समग्रेऽपि पदे संयोगादिलोपलत्वणत्वेषु इत्यत्र इतरेतरयोगद्वन्द्वसमासः वर्तते। अतः इतरेतरयोगद्वन्द्वसमासस्य अस्य अन्तः अस्य गर्भे समासद्वयम् इतोपि भवति, बहुव्रीहिः षष्ठी तत्पुरुषश्च। अतः बहुव्रीहिः गर्भषष्ठी तत्पुरुषगर्भे पुनः वदामि, बहुव्रीहिः गर्भषष्ठी तत्पुरुषगर्भेतरेतरयोगद्वन्द्वसमासः अत्र वर्तते। सम्यक् भवतु। कथयति इति निषेधात्। आदौ मूलमेव पश्यन्तु। इति निषेधात् नाम पूर्वत्रासिद्धेन स्थानिवत् असिद्धकाण्डे वर्तते अयं णत्वविधिः, तथापि प्रकृते पूर्वत्रासिद्धेन स्थानिवत् इति स्थानिवद्भावनिषेधः नैव प्रवर्तते। कुतः? तस्य निषेधः उक्तः वर्तते अग्रिमेण एव वार्तिकेन। तस्य दोषसंयोगादिलोपलत्वणत्वेषु इत्यनेन णत्वविधौ कर्तव्ये पूर्वत्रासिद्धेन स्थानिवत् इति इदं वार्तिकं न प्रवर्तते। एवं खलु। तत्र अस्य निषेधवार्तिकस्य व्याख्यानं कुर्वन्
कथयन्नस्ति व्याख्याता। पश्यन्तु, संयोगादिलोपे लत्वे णत्वे च कर्तव्ये त्रयः विषयाः तत्र विग्रहवेलायामपि अस्माभिः ज्ञाताः। णत्वे च प्रकृते अस्माकं णत्वप्रसङ्गः एव वर्तते रसाभ्याम् इत्यादिना उच्यते। णत्वे च कर्तव्ये तस्य, तस्य नाम कस्य कथयति अग्रे, पूर्वत्रासिद्धेन स्थानिवदित्यस्य नाम इत्यस्य वचनस्य, इत्यस्य वार्तिकस्य अथवा इत्यस्य निषेधस्य दोषः नाम अन्वयमुखेन वार्तिकस्य व्याख्यानं कुर्वन् वर्तते। दोषः अर्थात् बाधः, अर्थात् अप्रवृत्तिरिति यावत्, एवं खलु, नाम तस्य प्रवृत्तिः न भवति येषु त्रिषु विधिषु कर्तव्येषु। यतः एते त्रयोऽपि विधयः असिद्धकाण्डस्थाः। संयोगादिलोपविधिः असिद्धकाण्डे वर्तते, लत्वविधिः असिद्धकाण्डे वर्तते, णत्वविधिः असिद्धकाण्डे वर्तते। तर्हि त्रयः अपि एते विधयः अस्माभिः यदा क्रियन्ते तदा तत्र स्थानिवद्भावः न प्रवर्तते। एतान् त्रीन् विधीन् विहाय अन्यत् यत् असिद्धकाण्डस्थं कार्यं वर्तते तत्र नाम आदेशः स्थानिवद्भावं न प्राप्नोति। तत्र तस्मिन् पूर्वत्रासिद्धे अर्थात् असिद्धकाण्डे न स्थानिवत् नाम स्थानिवद्भावः न भवति इत्युच्यते। सद्यः इदं भवतु, कदाचित् केनचन ज्ञापकेन अथवा विशिष्टविधानेन स्थलान्तरे अपि स्थानिवद्भावस्य निषेधः उक्तः स्यात्, एतत् स्थलत्रयं विहाय। परन्तु तत्स्थलं यदा च अग्रे आगमिष्यति, यदि आगमिष्यति तर्हि तत्रैव वयं द्रक्ष्यामः। सद्यः इदमेव भवतु, एतेषु त्रिषु विधिषु कर्तव्येषु पूर्वत्रासिद्धेन स्थानिवत् इति न भवति, अर्थात् तत्र स्थानिवद्भावः भवत्येव इत्यर्थः। एतान् त्रीन् विधीन् विहाय अन्ये ये त्रैपादिकस्थाः विधयः वर्तन्ते तेषु स्थानिवद्भावः न। कुतः? पूर्वत्रासिद्धेन स्थानिवत् इति निषेधात्। सम्यक्। तर्हि प्रकृते नाम अग्रे इदानीम् ऐकैकस्य उदाहरणं दास्यति। संयोगादिलोपविधौ स्थानिवद्भावस्य प्रवृत्तिः भवति, पूर्वत्रासिद्धेन स्थानिवत् इति न प्रवर्तते इत्यस्य एकम् उदाहरणं दास्यते। लत्वविधौ पूर्वत्रासिद्धेन स्थानिवत् इति न प्रवर्तते, अर्थात् स्थानिवद्भावः भवत्येव इत्यस्य अपरम् उदाहरणं दास्यते। णत्वविधौ स्थानिवद्भावस्य नाम पूर्वत्रासिद्धेन स्थानिवत् इति निषेधः न प्रवर्तते, अपि तु तत्र णत्वं नाम तत्र स्थानिवद्भावः भवत्येव इति च तस्य अपि एकम् उदाहरणं वक्ष्यते। यद्यपि णत्वविषये अस्माकं पुरतः उदाहरणमस्त्येव, यत्र वयं चर्चां कुर्वन्तः स्मः, यूष्णः इत्यत्र। वा न वा? तत्र पूर्वत्रासिद्धेन स्थानिवत् इति वार्तिकं प्राप्तं भवति, अत्र स्थानिवद्भावः एव न भवति, परन्तु तस्य दोषः संयोगादिलोपलत्वणत्वेषु इत्यनेन वार्तिकेन तत्र स्थानिवद्भावः सम्प्राप्त एव भवति। परन्तु अस्माकं तु तत्र तथापि क्लेशः नास्ति, यतः स्थानिवद्भावः यदा प्राप्तः भवति वयं तु ततः अपि तत्र अट्कुप्वाङ्मं व्यवायेपि इत्यनेन णत्वं कुर्मः खलु। अथवा अचः परस्मिन् पूर्वविधौ इत्यत्र यत् पक्षान्तरं स्वीकृतं पूर्वस्मादपि विधौ स्थानिवद्भावः भवति इति, तादृशः वा पक्षः आगत्य तत्र स्थानिवद्भावं प्रापयति यदि, तर्हि तत्रापि वयं
अट्कुवाङ्नुम् इत्यनेन अणत्वं कुर्मः, क्लेशो नास्ति। परन्तु तथा चेत् तर्हि णत्वविधौ स्थानिवद्भावस्य निषेधस्य कथनमेव कुतः? एवं खलु। निषेधस्य कथनमेव कुतः इति चेत् त्रैपाद्यां वर्तते तत्। तर्हि निषेधस्य कथनं यदि, तर्हि निषेधस्य निवारणमपि कुतः? नाम स्थानिवद्भावः भवत्येव। भवन्तस्तु अट्कुवाङ्नुम् इत्यनेन यूषण इत्यादिषु णत्वं करिष्यन्त्येव, कुर्वन्त्येव। तर्हि स्थानिवद्भावः न भवति इत्यस्य वचनस्य निषेधस्य किं प्रयोजनम्? अर्थात् स्थानिवद्भावः भवति चेदपि किं साधितम् इति चेत् तथा न। यूषणः इति एकत्र एव स्थानिवद्भावत्वेन अकारलाभः, नाम स्थानिधर्मलाभः भवति। परन्तु तत्रापि वयम् अट्कुवाङ्नुम् इत्यनेन णत्वं कुर्मः, अतः स्थानिवद्भावः सः व्यर्थः चेत् तथा न। उदाहरणान्तरं द्रक्ष्यते, व्याख्यात्रा वक्ष्यते। णत्वविधौ स्थानिवद्भावस्य असिद्धकाण्डे अपि तत्र प्रयोजनम् अस्ति, तस्य उदाहरणं वक्ष्यते, व्याख्यात्रा वक्ष्यते। अपि च वयं यद्यपि सद्यः व्याख्यात्रा तत्र संक्षेपेण तानि उदाहरणानि उच्यमानानि वर्तन्ते। प्रकरणशः वयं नाम प्रकरणे वयम् एतत् विचारत्रितयम् अपि, नाम संयोगादिलोपविधौ, लत्वविधौ, णत्वविधौ च स्थानिवद्भावः भवत्येव इति यथा यथा तत्तत् प्रकरणम् अस्माकं पुरतः उपस्थितं भविष्यति, तत्र तत्र वयं द्रक्ष्यामः। समीचीनं। किञ्च इदानीं क्रमशः एकमेकम् उदाहरणं पश्यामः। व्याख्याता कथयन् अस्ति अग्रे, पश्यन्तु। संयोगादिलोपे यथा इति। संयोगादिलोपे पूर्वत्रासिद्धेन स्थानिवत् इति न प्रवर्तते, अपि तु तस्य वार्तिकस्य संयोगादिलोपे कर्तव्ये निषेधः भवति। अर्थात् संयोगादिलोपे कर्तव्ये स्थानिवद्भावः प्रवर्तते एव, अर्थात् आदेशः स्थानिवत् भवत्येव इत्यस्य उच्यमानम्। समीचीनम्। उदाहरति। वयं यावच्छक्यं, यद्यपि एतानि उदाहरणानि मूले नोक्तानि वर्तन्ते, परन्तु यावच्छक्यं यथाशक्ति एतेषाम् अवगमनाय वयं यत्नं करिष्यामः। तर्हि अग्रिमेषु प्रकरणेषु अस्माकं सरलता भविष्यति। तथा यावच्छक्यं तत्र प्रवर्तनीयम्। अस्तु, कथयति। चक्र्यत्र इत्यस्य उदाहरणम् एवं किल। चक्र्यत्र इति उदाहरणं न अस्माकं कृते नूतनम्। इदम् उदाहरणम् इकोसवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रपठनवेलायाम् अस्माभिः साधितमासीत्। समीचीनं। कथयति। इह नाम सर्वादौ, नाम अस्तु, अग्रिमव्याख्यातुः पङ्क्तेः अपि पठनात् पूर्वम् अस्य रूपसिद्धेः विषये किञ्चित् चर्चयामः। चक्री अत्र, शाकल्यह्रस्वः भवति, चक्रि अत्र, एवं खलु। यण् अपि अत्र भवति, चक्र य अत्र, अर्थात् रेफोत्तरवर्तीयः इकारः, तस्य स्थाने यकारः भवति, एवं किल। तर्हि आदेशः यकारः वर्तते, स्थाने इकारः वर्तते इति स्पष्टतया ज्ञायते। तत्र कथयति। इह अचः परस्मिन् इति यणादेशस्य स्थानिवद्भावात्, एवं खलु। स्कोः संयोगाद्योरन्ते च इति ककारलोपो न इति, एवं खलु। तत्र स्कोः संयोगाद्योरन्ते च
तेन सूत्रेण किमुच्यते, संयोगादि सकारककारः सकारः ककारः वा यः वर्तते तस्य लोपः भवति यदि पदस्य अन्ते सः संयोगः भवति तर्हि। एवं खलु। तर्हि इदानीं पश्यन्तु, अत्र यणविधानानन्तरं तत्र रेफयकारयोः मध्ये संयोगः सम्प्राप्तः, अलोनन्तराः संयोगः। सम्यक्। तत्संयोगादिः वर्तते ककारः वा न वा, तस्य लोपः भवेत्। केन? स्कोः संयोगाद्योरन्ते च इति। तस्य सूत्रार्थः मया सरलतया उक्तः एव। नाम अन्ते, नाम पदान्ते यदि संयोगः भवति, तत्संयोगादिः यदि ककारः अथवा सकारः, तर्हि तस्य ककारस्य सकारस्य वा लोपः भवति इति तस्य अर्थः। अग्रे इदं सूत्रं पठिष्यते, अस्य सूत्रस्य उदाहरणानि च अग्रे पठिष्यन्ते। सद्यः तु अत्र अस्य सूत्रस्य प्राप्तिः वर्तते यणादेशात् अनन्तरम्। समीचीनं। तर्हि प्रकृते यः ककारः वर्तते, पश्यन्तु, एवम् आनुपूर्वी एवं वर्तते, च अ क र य कर य। एतस् अत्र संयुक्तवर्णत्वं वर्तते एतेषु त्रिषु। अत्र य यः वर्तते सः कस्य स्थाने आगतः? इकारस्य स्थाने आगतः। तच्च चक्री इति पदस्य अवयवः वर्तते। चक्री इति पदस्य अन्ते इकारः, अतः तस्य स्थाने आगतः एषः यकारः, सोऽपि पदस्य अन्ते। स च यकारः रेफेण सह संयुक्तः सन् संयोगसंज्ञां लभते। अतः प्रकृते रेफयकारयोः संयोगः वर्तते। रेफयकारयोः संयोगः यः अयं वर्तते, एवं खलु, तस्मात् पूर्वं तस्मात् संयोगात् पूर्वः ककारः वर्तते, अर्थात् अस्य संयोगस्य आदिः ककारः वर्तते। अयं ककारः संयोगादिः वर्तते। अतः स्कोः संयोगाद्योरन्ते च इत्यनेन तस्य ककारस्य लोपः प्राप्नोति। यदि ककारस्य लोपः अत्र स्यात् तर्हि चक्र्यत्र इति रूपं न स्यात्, चर्यत्र इति अनिष्टं रूपं स्यात्। तर्हि कथं वा अत्र विद्यमानस्य अकारस्य नैव, कथं वा अत्र विद्यमानस्य ककारस्य संयोगात् स्कोः संयोगाद्योरन्ते च इत्यनेन संयोगादिलोपः यः प्राप्तः वर्तते, तस्य संयोगादिलोपस्य निवृत्तिः स्यात् इति चेत् एकः एव उपायः। कः? तत्र यः यणादेशः विहितः सः स्थानिवत् कर्तव्यः। स्थानिवद्भावत्वं तस्मिन् आरोपणीयम्। एवं खलु। तर्हि कः आदेशः कृतः? यण् इति आदेशः कृतः। कस्य स्थाने कृतः? इकारस्य स्थाने कृतः। कः यण् अत्र? यकारः। सः इवत् कर्तव्यः। चक्री इत्यत्र विद्यमानः यः इकारः तद्वत् कर्तव्यः। समीचीनम्। तर्हि तत्र यः यकारः सः इधर्मं प्राप्नोति इति कृत्वा इदानीम् अस्माभिः रेफयकारयोः संयोगः अत्र वक्तुं न शक्यते, यतः परतः इदानीं यकारः नास्ति। सः स्थानिवद्भावं प्राप्तवान् वर्तते, अर्थात् सः
इकारधर्मं प्राप्तवान् वर्तते। इकारश्च स्वरः। स्वरः यदि सः अस्ति तर्हि रेफस्वरयोस्तु संयोगः भवितुं नार्हति। आम्, ककाररेफयोः संयोगः भविष्यति, परन्तु तस्मात् संयोगात् पूर्वं सकारः नास्ति, ककारः नास्ति। एवं खलु? अधुना यस्माच्च पूर्वं ककारः वर्तते स्थानिवद्भावानन्तरं, सः तु केवलः यकार एवं सः तु केवलः रेफः। यतः स्थानिवद्भावानन्तरं परतः इदानीं यकारः केवलः दृश्यते, परन्तु सः इदानीं सर्वात्मना स्वरधर्मं प्राप्तवान् वर्तते स्थानिवद्भावेन। एवं खलु? अतः स्थानिवद्भावम् आश्रित्य एषः यः ककारः, सः ककारः संयोगादित्वं न प्राप्नोति, संयोगादित्वं न प्राप्नोति इति कृत्वा स्कोः संयोगाद्योरन्ते च इत्यनेन सूत्रेण तत्र तस्य ककारस्य लोपः अपि भवितुं नार्हति। यदि तु पूर्वत्रासिद्धेन स्थानिवत् इत्येव उच्येत तर्हि स्कोः संयोगाद्योरन्ते च इति असिद्धकाण्डे यत् उक्तं सूत्रम्, एवं खलु? तस्मिन् संयोगादिलोपे कर्तव्ये अपि स्थानिवद्भावः न स्यात्। स्थानिवद्भावः यदि न स्यात् तर्हि यकारः इकारधर्मं न प्राप्नुयात्। यकारः इकारधर्मं न यदि प्राप्नुयात् तर्हि रेफयकारयोः संयोगः तथैव तिष्ठेत्। सः संयोगः तथैव यदि तिष्ठेत् तर्हि स्कोः संयोगाद्योरन्ते च इत्यनेन सूत्रेण ककारस्य लोपः अपि स्यात्। ककारस्य लोपः यदि स्यात् तर्हि अनिष्टं रूपं चर्यत्र इति स्यात्। अतः अस्य वार्तिकस्य पूर्वत्रासिद्धेन स्थानिवत् इत्यस्य संयोगादिलोपे कर्तव्ये, नाम संयोगादिलोपाख्ये त्रैपादिके कार्ये कर्तव्ये अप्रवृत्तिः उच्यते तस्य दोषः संयोगादिलोपलत्वणत्वेषु इत्यनेन वार्तिकेन। समीचीनम् इति संयोगादिलोपे कर्तव्ये पूर्वत्रासिद्धेन स्थानिवत् इत्यस्य अप्रवृत्तेः उदाहरणम्। द्वितीयः विषयः कः उक्तः? लत्वम् इति। तत्र लत्वं यत् लत्वकार्यं यद् वर्तते तत् कार्यमपि तत्र त्रैपादिकं भवति। तत्र व्याख्यात्र अत्रैव मूले सूत्रं वक्ष्यते। तत्र अचिविभाषा इति। तस्य अर्थः भवति गिरतेः रेफस्य, अर्थात् गिर् इति धातुः यः वर्तते तस्य रेफस्य लो वा अजादौ प्रत्यये, अर्थात् लत्वं विकल्पेन भवति कदा? यदा अजादिप्रत्ययः परतः भवति तदा गिरति गिलति इति उदाहरणद्वयं तत्र साध्यते। एवं खलु? गृनिगर्णे इति धातुः भवति, तस्य ऋत् इद्धातोः इत्यनेन इदादेशः रपरसन् भवति, गिर् इति आगच्छति, मध्ये विकरणप्रत्ययः भवति गिर् अ ति। सम्यक्। इदानीं गिर अति इत्यवस्थायां रेफः अत्र हलवर्णः, अचोविभाषा अचिविभाषा इत्यनेन सूत्रेण विकल्पेन रेफस्य लत्वं विधीयते। गिरति गिलति इति तत्र रूपद्वयं वर्तते। परन्तु अत्र तु अस्माभिः भिन्नम् उदाहरणम् अस्ति चर्च्यमानं। तत् किं? तद्वर्तते निगाल्यते। कथयति व्याख्याता? लत्वे यथा निगाल्यते इति। अत्र नि उपसर्गपूर्वकः गृधातुः भवति, तस्मात् अत्र णिच् प्रत्ययः विधीयते। एवं खलु? तत्र
नि गृ इ इति। ततश्च तत्र ऋति धातोः इत्यनेन ऋ वर्णस्य स्थाने इर् इति आदेशः। नि गिर् इ। तदनन्तरं प्रकृते निर् नैव तथा वा, तथा न स्यात्। यतोहि अत्र गाल्यत् इति कुतः आगच्छति तद् द्रष्टव्यं। धातुस्तु सः एव गिर् इत्येव, तथापि अत्र व्युत्पत्तिप्रकारः भिन्नः उच्यते। अत्र इदादेशः इति न, परन्तु वृद्धिः भवति। गिरति गिलति इत्यत्र तु इदादेशः भवति, परन्तु प्रकृते वृद्धिः भवति। नाम तदेव गृ निगरणे इति धातुः खलु भवति, तस्मात् अणिच् प्रत्ययः क्रियते, तस्य इकारः अवशिष्यते। नि इति उपसर्गः अस्ति। का स्थितिः? नि गृ इ, दीर्घ ऋ वर्णः, सम्यक्। तस्य इदानीं वृद्धिः भवति अचोङ्ण्यणिति इत्यनेन। आर् इति, नाम आ इति वृद्धिवर्णः यद्यपि लभ्यते, परन्तु तत्र उरण् इत्यनेन रपरः सन् सः आवर्णः वृद्धिवर्णः अत्र आगच्छति। अतः नि गार् इ इति भवति, सम्यक्। तदनन्तरं तत्र कर्मणि प्रयोगः एषः भवति। कर्मणि प्रयोगः भवति इति कृत्वा अत्र यक् इति प्रत्ययः, सार्वधातुके यक् इति प्रत्ययः आगच्छति। तदनन्तरं नि गार् य इति स्थितिः भवति। णिच् अपि अस्ति खलु, नि गार् इ य इति भवति, सम्यक्। तदनन्तरं णिच् यः वर्तते तस्य लोपः भवति, णेर्णिटि, एवं खलु। णिचः लोपः नाम इ यः आसीत् तस्य लोपः भवति। तर्हि किम् अवशिष्यते? नि गार् य इत्येव अवशिष्यते, समीचीनम्। इदानीं नि गार् य इत्यवस्थायां तत्र यः रेफः तस्य अचिविभाषा इत्यनेन तत्र लत्वं भवति, समीचीनं। विकल्पेन लत्वं भवति, यतः अचिविभाषा विकल्पेन खलु लत्वं क्रियते, अतः रेफः यः वर्तते तस्य स्थाने लत्वं भवति। यथा गिरति गिलति इति रूपद्वयम् आगतं खलु, तद्वदत्रापि निगाल्यते निगाल्यते निगार्यते इति रूपद्वयम् अत्र भवति, समीचीनम्। अधुना अत्र अस्माकं विचारः कः? पश्यन्तु, अत्र अचिविभाषा इति यदिदं विधानं तद्विधानं त्रिपादिस्थम्, अष्टमाध्यायस्य द्वितीयपादस्य 21तमं सूत्रं तद् भवति, एवं किल। तर्हि यदि अत्रापि पूर्वत्रासिद्धेन स्थानिवत् इति यदि आश्रीयते, नाम इति वार्तिकं यदि उच्यते, तर्हि णिलोपः कृतः खलु, अर्थात् णि इत्यस्य इ इति अवशिष्टः, तस्य लोपः यः कृतः, तस्य लोपात् परं तत्र स्थानिवद्भावः एव न स्यात्। नाम अयं लोपः स्थानिवत् न स्यात्, अर्थात् ईवत् न स्यात्, लोपादेशः ईवत् न स्यात्। यदि अयं लोपादेशः ईवत् न स्यात् तर्हि तत्र अचिविभाषा इत्यस्मै सूत्राय रेफात् परतः अच न लभ्येत। रेफात् परतः साक्षात् यकः यकारः व्यञ्जनरूपः यः अस्ति सः लभ्येत, वा न वा? तर्हि अचपरकत्वाभावे तेन अत्र लत्वमेव न स्यात्, रेफः एव स्यात्। निगार्यते इत्येव रूपं स्यात्, निगाल्यते इति तु न स्यात्।
अतः तत्र उच्यते लत्वविधौ पूर्वत्रा सिद्धे न स्थानिवत् इति वार्तिकं न प्रवर्तते इति। अर्थात् अत्र स्थानिवद्भावः भवत्येव इति। समीचीनं। स्थानिवद्भावस्य मूलप्रवर्तकं तु अचः परस्मिन् पूर्वविधौ इत्येव। अत्रापि पूर्वं तत्र अधुनैव उदाहरणं चक्रेत्र इति दृष्टं। तत्रापि चक्रेत्र इत्यत्रापि प्रकृते अपि तत्र अनपेक्षितः विधिः प्राप्यमाणः आसीत्। चक्रेत्र इत्यत्र कः ककारलोपः, तस्य वारणं कृतम्। अत्र अपेक्षितः विधिः अप्राप्यमाणः अस्ति, अतः तस्य सम्प्राप्तिः कारिता स्थानिवद्भावेन। किं लत्वम् इति। समीचीनम्। अतः तत्र लत्वविधौ स्थानिवद्भावः भवत्येव इति भावः। समीचीनम्। आम्, तर्हि लत्वविधौ अपि अस्माभिः इदं चर्चितम्। इदानीम् अग्रे कथयति। अणत्वे यथा माशवपनी। इदम् अधुना द्रष्टव्यम्। माशवपनी इति कथयति। वपतेर्ल्युट् माषाणां वपनि माशवपनी एवं खलु। तत्र वप इति धातुः, तस्मात् ल्युट् प्रत्ययः क्रियते। वपनी इत्यस्य रूपसिद्धिं कथयन् अस्ति। वप् यु इत्यस्य स्थाने युवोरनाकौ इत्यनेन अनादेशः। वप् अन वपन। अग्रे कथयति उगित्वात् ङीप् एवं खलु। ल्युट् उगित् वर्तते खलु, अतः उगिदन्तत्वं यतः तत्र उकारः वर्तते तस्यापि इतसंज्ञा वर्तते ल्युटि। अतः उगिदन्तत्वात् प्रकृते ङीप् भवति स्त्रियाम्। अतः वपन इ। अग्रे कथयति वपन इ इत्यवस्थायां यस्येचिति नकारात् अकारस्य लोपः। एवं खलु। का स्थितिः जायते? वपुन् इ वपनी एवं किल। अत्र आदेशः कः इति चेत् लोपः। स्थानी कः इति चेत् वपन इत्यत्र नकारोत्तरवर्ती अकारः स्थानी। समीचीनं। किञ्च प्रकृते तत्र यत् त्रैपादिकं शास्त्रमादाय अस्माभिः विचारं कर्तव्यं वर्तते, तद् प्रातिपदिकान्त नुं विभक्तिषु इति भवति। तच्च अणत्वप्रकरणस्थं सूत्रम्। अणत्वप्रकरणञ्च त्रिपाद्यां भवति, वयं जानीमः। यथा रसाभ्यां नोणः समानपदे इत्यत्र विचारितं, तस्यैव अधिकारे प्रातिपदिकान्त नुं विभक्तिषु च इत्यपि भवति। पूर्वं प्राक्प्रकरणेषु तत्र प्रायः 2-3 स्थलेषु एतावता प्रातिपदिकान्त नुं विभक्तिषु च इति सूत्रं वयं श्रुतवन्तः स्मः। समीचीनम्। अस्तु। तर्हि लोपः कृतः। आदेशः लोपः वर्तते, स्थानी तु अकारः वर्तते इति च वयं जानीमः। समीचीनम्। ततः अग्रे कथयति इह अकारलोपस्य स्थानिवत्वेन। लोपः यः वर्तते सः स्थानिवद्भावं प्राप्नोति, अर्थात् अकारधर्मं प्राप्नोति। समीचीनं। कथयति नकारस्य प्रातिपदिकान्तत्वाभावात्। एवं खलु। नाम यः नकारः वर्तते सः नकारः प्रातिपदिकान्ते न भवति। प्रातिपदिकान्तत्वाभावात् प्रातिपदिकान्तनुं विभक्तिषु च इति णत्वं न। एवं खलु। इदानीम् अत्रत्यः विचारः यदि अवगन्तव्यः तर्हि तत्र
प्रातिपदिकान्तनुं विभक्तिषु च इत्यस्य सूत्रस्य तत्र अस्माभिः अर्थः ईषद् ज्ञातव्यः भवति। पूर्वमपि चर्चितः, परन्तु सद्यः अत्रापि चर्च्यते। एवं किल? तत्र तेन सूत्रेण किमुच्यते चेत् पूर्वपदस्थात् निमित्तात्। नाम तत्र निमित्तं किं? रेफः षकारः ऋवर्णो वा। सः पूर्वपदे यदि भवति, नैमित्तिकं तु उत्तरपदे यदि वर्तते। प्रकृते तथैव अस्ति खलु। अत्र पदद्वयं वर्तते, माष वपन। एवं खलु। तदनन्तरं वयं तत्र ङी प्रत्ययं कुर्मः खलु। वपनी इत्यत्रापि मूलप्रातिपदिकं किं? वपन। तर्हि निमित्तं पूर्वपदे वर्तते। पूर्वपदं किं वर्तते? माष। उत्तरपदं किं वर्तते? वपन। एवं खलु। तर्हि यस्य चैत्यनेन ङीपि परतः अकारस्य लोपः खलु कृतः। अकारलोपानन्तरं किं प्रातिपदिकमवशिष्टं? माष वपन् नान्तं प्रातिपदिकम्। ततः प्रातिपदिकान्तनुं विभक्तिषु किं कथयति? नाम यदि पूर्वपदस्थान्निमित्तात् परतः नाम उत्तरपदे यदि नकारः प्रातिपदिकान्ते भवति, नाम प्रातिपदिकस्य अन्ते यदि भवति, तर्हि तस्य णकारः भवति। एवं खलु। यद्यपि तस्य उदाहरणानि तु अस्माभिः अग्रे पठिष्यन्ते। व्रीहिवापाणि, माषवापिणौ इत्यादीनि अग्रे ज्ञास्यन्ते, अग्रे पठिष्यन्ते। परन्तु प्रकृते अकारलोपानन्तरम् अन्ते नकारः लभ्यते इति कृत्वा तस्यापि णत्वं स्यात् प्रातिपदिकान्तनुं विभक्तिषु इत्यनेन सूत्रेण, नुं विभक्तिषु च इत्यनेन सूत्रेण। तथा चेत् माषवपणी इति णत्वयुक्तः अनिष्टः प्रयोगः स्यात्। स तु प्रयोगः नापेक्षितः। अतः अत्र णत्वविधौ पूर्वत्रासिद्धे न स्थानिवत् इति न प्रवर्तते। अस्य अत्र प्रवृत्तिः न भवति, अपि तु अत्र स्थानिवद्भावः भवत्येव। पूर्वत्रासिद्धेन स्थानिवत् इत्यस्य तस्य दोषसंयोगात् लोपलत्व णत्वेषु, णत्वे कर्तव्ये, अत्र णत्वे कर्तव्ये अपि अत्र स्थानिवद्भावः अचः परस्मिन् पूर्वविधौ इत्यनेन भवत्येव। अतः अत्र लोपः यः वर्तते सः अकारवत्, नाम तत्र लुप्तः यः स्थानि तद्वत् भवति। तद्वत् यदि भवति तर्हि अधुना वपन इति प्रातिपदिकस्य अन्ते नकारः न भवति, अपि तु स्थानिवद्भावेन लब्धः अकारः भवति। समीचीनम्। एषः अकारः अधुना यदा अत्र लब्धः तदा नकारस्य प्रातिपदिकान्ते अभावात् प्रातिपदिकान्तनुं विभक्तिषु च इत्यस्य प्रवृत्तिः भवितुं नार्हति। अतः णत्वे तत्र णत्वे कर्तव्ये तत्र स्थानिवद्भावः भवत्येव। अतः तस्य प्रयोजनं माषवपनी इत्यादिषु भवति इति भावः। समीचीनम्। एवमेव यूषन्भ्यां तत्र अकारलोपः कृतः, तत्र णत्वे कृते अपि स्थानिवद्भावः भवति। लोपः अवत् भवति। षकारोत्तरवर्ती अ यः वर्तते, यस्य अल्लोपो नः इत्यनेन लोपः कृतः, सः अवत् भवति। परन्तु हानिः तथापि नास्ति। इष्टं रूपं लभ्यते। तेन अकारेण व्यवधाने सत्यपि रसाभ्याम् इत्यनेन णत्वं तत्र न भवति चेदपि तत्र अट्कुमाङ्नुं व्यवायेपि इत्यनेन सूत्रेण अस्माभिः णत्वं कर्तुं शक्यते इति पश्यन्तु।
यूषन्नादेशम् आदाय अस्माकं कृते महती काचित् व्यवस्था महाभाष्यग्रन्थस्था तत्र वार्तिकानि च यानि सन्ति, वार्तिकद्वयं च यद् वर्तते पूर्वोत्तरासिद्धेन स्थानिवत् तस्य दोषसंयोगादिलोपलत्वणत्वेषु इति वार्तिकद्वयम् अतीव महत्त्वपूर्णं, यस्य च उत्तरोत्तरप्रकरणेषु महती आवश्यकता तत्र तत्र भविष्यति। तदिदं वार्तिकद्वयं च अस्माकं कृते बोधितं। तर्हि एतावान् विशेषः। तत्र वस्तुतः यूषन्नादेशसम्बद्धः, यूषन्नादेशे अपि णत्वप्रपञ्चनं यत् कृतं तद् णत्वविधौ एतावान् विशेषः अत्र वर्तते। एतद् एकं णत्वव्याजं पुरस्कृत्य अथवा णत्वविधिं पुरस्कृत्य अस्माभिः बह्व्यः व्यवस्थाः अत्र साधिताः, यत्नेन अत्र इमाः अवगन्तव्याः। यतः यदि अत्र अवगताः स्युः तर्हि अग्रिमप्रकरणे तत्र सरलता अस्माकं भविष्यति। समीचीनम्। अग्रे कथयति। व्याख्याता। आम्, तर्हि एतावता वयं द्वितीयाविभक्तेः द्विवचने यूषन्नादेशपक्षे रूपं साधितवन्तः। यूषन्नादेशाभावे तु सर्वत्र क्लेशः एव नास्ति, तत्र तु रामवत् रूपाणि भविष्यन्ति इति कृत्वा सा तु समस्या एव नास्ति। अस्माभिः मुख्यतया यूषन्नादेशपक्षे एव चर्चा क्रियमाणा वर्तते। तर्हि द्वितीया विभक्तिः सम्पन्ना। तृतीया विभक्तेः एकवचनं प्रति आगच्छामः। तत्रापि एवमेव, नाम यूष टा इत्यवस्थायाम् अल्लोपो नः इत्यनेन षकारोत्तरवर्तिनः अकारस्य लोपः यूष्न् आ। तदनन्तरं रसाभ्यां नोणः इत्यनेन वा अथवा स्थानिपद्भावेन अकारः यदि आश्रितः तर्हि अट्कुपाङ्नुं व्यवायेपि इत्यनेन वा णत्वे सति यूष्णा इति रूपं भवति। समीचीनम्। अग्रे तृतीयाविभक्तेः द्विवचनं वर्तते। प्रत्ययः तत्र भवति भ्याम् इति वयं जानीमः। अतः तत्र कथयन्नस्ति व्याख्याता यूषन् भ्याम् इति स्थिते इत्यवस्थायां तत्र अधुना रूपमत्र भविष्यति यूषभ्यां। स च तदैव सम्भवति यदि नकारस्य अत्र लोपः क्रियते। यूषन्नादेशाभावपक्षे तु यूषाभ्यां रामाभ्याम् इति रूपं यथा सुपि चैत्यनेन दीर्घे सति यूषाभ्याम् इति रूपं भवति। परन्तु यूषन्नादेशपक्षे तु तत्र यूषभ्याम् इति प्रयोगः भवति। तञ्च प्रयोगं वयं तदा एव प्राप्तुं शक्नुमः यदि तत्र विद्यमानः यूषन् इत्यत्र यः नकारः वर्तते तस्य नकारस्य लोपः स्यात्। तस्य नकारस्य च लोपार्थमेव इदानीम् अग्रिमं सूत्रं तत्र वर्तते आरभ्यमाणं। तच्च एवं न लोपः प्रातिपदिकान्तस्य इति पदपरिचयं प्राप्नुमः। व्याख्याता स्वयं पदपरिचयम् अत्र कारयन् वर्तते, यतोहि विशेषः अत्र पदेषु वर्तते। कथयति न इति स्थानषष्ठ्यन्तं पृथक् पदं। न लोप इति एकं पदं न, परन्तु न इति पृथक् वर्तते। एवं खलु? तत्रापि कीदृशं स्थानषष्ठ्यन्तम्। एवं खलु? नाम तत्र मूलशब्दः न इति वर्तते, व्यञ्जनरूपः न इति। तस्य षष्ठीविभक्तेः एकवचने नः इति भवति। अग्रे कथयति षष्ठी यदि अस्ति तर्हि जगतः इति षष्ठ्यन्तवत् विसर्गः कुतः न श्रूयते?
नाम अस् प्रत्ययः न अस् नस् सस्य ऋतुविसर्गे सति नः इति कुतः न श्रूयते इति चेत् अग्रे कथयति। आर्षः षष्ठ्याः लुक् इति, नाम अत्र षष्ठ्याः लुक् वर्तते। आम्, तर्हि षष्ठ्याः लुक् यदि उच्यमानः वर्तते तर्हि मूलशब्दः तत्र न इति व्यञ्जनरूपः नास्ति, मया असङ्गतम् उक्तं। कः वर्तते? अकारान्तः न इति मूलशब्दः वर्तते, सम्यक्। परन्तु इति स्मर्तव्यं, सः अकारः केवलः उच्चारणार्थकः, उच्चारणसौकर्यार्थकः। विवक्षितं तु अत्र केवलं न इति व्यञ्जनमेव। समीचीनम्। अतः कथयति आर्षः षष्ठ्याः लुक्, एवं खलु। यथा वेदे विभक्ति लुक् भवति, सुपां सुलुक् पूर्वसवर्णाच्छेया डाड्या याजालः इत्यादिभिः सूत्रैः, तद्वद् अत्रापि विभक्तेः लुक् आर्षत्वात् साधुः मन्तव्यः। समीचीनम्। अन्यथा नस्य लोपः प्रातिपदिकान्तस्य इति उच्येत, परन्तु लाघवप्रियः सूत्रकारः आचार्यः न इत्येव वदति। उत्तरवर्तिनश्च व्याख्यातारः तस्य अभिप्रायं जानन्ति, अस्मान् च बोधयन्ति महाभाष्यकारादयः। समीचीनं। कथयति नकारस्य लोपः स्यादित्यर्थः। द्वितीयं पदं किं वर्तते? लोपः। तच्च पदं प्रथमाविभक्तेः एकवचनान्तं वर्तते, एवं खलु। न लोपः। तदनन्तरं किं कथयन्नस्ति तत् पश्यामः। अन्तस्य इति नकारस्य विशेषणं। वस्तुतः अग्रिमं पदं किं वर्तते? प्रातिपदिक इति। तदपि षष्ठ्यन्तमेव वर्तते, अग्रे वक्ष्यते। तत्रापि विभक्ति लुक् एव वर्तते। वस्तुतः सूत्रस्य स्वरूपं किं? नस्य लोपः प्रातिपदिकस्य अन्तस्य, एवं वर्तते वस्तुतः सूत्रस्य वास्तविकं स्वरूपं। परन्तु विधानेन इदं सूत्रम् अत्र निर्दिष्टं वर्तते। समीचीनं। प्रातिपदिक इत्यपि षष्ठ्यन्तं भवति, अग्रे वक्ष्यते। तत्र विभक्ति लुक् वर्तते, अग्रे वक्ष्यते। अन्तस्य इत्यस्य विषये आदौ व्याख्याता कथयन्नस्ति। किं कथयति पश्यन्तु। अन्तस्य इति नकारस्य विशेषणम्, एवं किल। अन्तस्य इति यद् वर्तते तत् नकारस्य विशेषणं वर्तते। अर्थात् न तत्र नस्य इति वर्तते खलु अर्थः, अर्थात् नकारस्य इति अर्थः वर्तते खलु। कीदृशस्य नकारस्य इति चेत् तस्य विशेषणं सूत्रे एव वर्तते। किं? न अन्तस्य नकारस्य, एवं खलु। कथयति अत एव नस्य विशेषणसापेक्षत्वात् लोपशब्देन समासो न भवति असामर्थ्यात् इति। तत्र विशेषणसापेक्षत्वाल् इति उक्तं। तत्र सन्धिवशात् तोर्लि इति वशात् तकारस्य लकारः एषः। वस्तुतः सापेक्षत्वात् इत्येव वर्तते तत्, एवं खलु। नाम न लोपः इति कुतः न उच्यते, समासः कुतः न उच्यते इति तत्र सामर्थ्यं नास्ति, व्यपेक्षा नास्ति, योग्यता नास्ति। कुतः? तदेव। अतएव नस्य विशेषणसापेक्षत्वात्, नाम तस्य विशेषणस्य सूत्रे सापेक्षत्वं वर्तते। अन्तस्य इत्यस्य इति तस्य विशेषणं वर्तते, तत्र अन्वयः तस्य वर्तते, न तु लोपशब्दे अन्वयः तस्य वर्तते। लोपशब्दे तत्र सम्बन्धः वर्तते, परन्तु साक्षात् सम्बन्धस्तु तस्य विशेषणेन सह वर्तते आदौ, एवं खलु। तर्हि तत्र उच्यते लोपशब्देन समासः न भवति असामर्थ्यात्, नाम सामर्थ्यं तत्र नास्ति इति कृत्वा। समीचीनम्। अत्र सूत्रार्थसम्पादनाय, सूत्रार्थस्य अवगमनाय बहुविधम् अस्माभिः श्रोतव्यम्, अपि च अग्रे पठनीयं वर्तते। तद् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् समयसमाप्तिकारणात् अत्रैव उपसंह्रियते।
अत्रैव वयं मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य तत्र 53 पाठः अथवा 53तमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।